अथ मुक्ति पंचकम्। आचार्यः परिसेव्यतां शिवकरं लिंगं सदा धार्यतां नित्यं जंगम ईड्यतां परतरं पादोदकं पीयतां शुद्धान्नं परिगृह्यतां भवहरं भस्मानुसंलिप्यतां पञ्चाचार्यपदाम्बुजेषु सततं चेतः समाधीयतां रुद्राक्षः परिधार्यतां प्रियकरी पञ्चाक्षरी जप्यतां पञ्चाचारचयोर्जतां पशुपतिः पञ्चाननः पूज्यतां पञ्चक्लेशगणोर्द्यतां भ्रमकरः पञ्चायुधो भ्रश्यतां पञ्चाचार्यपदाम्बुजेषु सततं चेतः समाधीयतां धर्मे दुर्मतिरुज्यतां श्रुतिमतं कर्मस्वनुष्ठीयतां शर्मत्वं परिभाव्यतां दृढतरं प्राक् कर्म संहार्यतां शान्तिः सन्ततमीप्स्यतां गुरुकुले भक्तिः समाश्रीयतां पञ्चाचार्यपदाम्बुजेषु सततं चेतः समाधीयतां वेदार्थो हि विचार्यतां गुरुकृतं सूत्रं समालोच्यतां तद्भाष्यं सुसमीक्ष्यतां गुरुमुखाच्चैवागमः श्रूयतां दुस्तर्कः परिभूयतां शिवमयं ज्ञानं च सम्पाद्यतां पञ्चाचार्यपदाम्बुजेषु सततं चेतः समाधीयतां मोहो ब्रह्मणि बध्यतां तदपरे बाढं समुत्सृज्यतां सर्वं शैवमितीर्यतां परशिवाद्वैते मतिर्युज्यतां कैवल्यं परिमृग्यतां परशिव ब्रह्मेत्यहं भाव्यतां पञ्चाचार्यपदाम्बुजेषु सततं चेतः समाधीयतां काशीनाथकविप्रोक्तं पञ्चकं भक्तकञ्चुकं यः पठेत् परया भक्त्या स याति परमं पदम्। ॐ शान्तिः शान्तिः शान्तिः। श्रीमद्जगद्गुरु पञ्चाचार्य महाराज की जय।